श्रीगुरवे नमः। श्रीकाञ्च्या भगवत्पादैरादिमैरवतारिते मूलाग्राय महापीठे शाष्टषष्टितमो गुरुः। भूद्वानर्गप्रभावैः स्वैत्रैलोक्यं मङ्गलं कुरु कामाक्षिरूपसम्पन्न दिव्यमङ्गल विग्रह। द्वितीय भगवत्पाद नाम वैभव विश्रुत महास्वामीति विख्यात कीर्तनीय गुणोज्ज्वल। अव्याज करुणापूर्ण दीर्घाक्ष स्वर्णभास्वर जीवन् मुक्ताग्रणीर्नित्यम्।